योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च सद्ग्रन्थं सेवमानाः श्रवणरसिकाः भावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन रसराजप्रभोः अनुकम्पया विभुवरस्य वात्सल्येन अद्य पुनरेकवारम् अस्माभिः वैशाखमासे कृष्णपक्षे द्वितीयायां बुधवासरे एतदनुसारं मे मासस्य 14 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां पुनरेकवारं हृदा मुदा च स्वागतं कृत्वा मङ्गलाचरणपूर्वकं वयं विवेकचूडामणिरितिग्रन्थस्य आश्रयं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् अत्र उपदेशः वर्तते। तस्मिन् प्रकरणग्रन्थे यः अन्तिमः उपदेशः वर्तते। अध्यात्मपरम्परायां यद् महत्त्वं वर्तते श्रीमद्भगवद्गीतायाः तद्वद् दार्शनिकपरम्परायां महत्त्वमस्ति विवेकचूडामणिरितिग्रन्थस्य। पुनश्च यथा आचार्यचरणाः श्रीमद्वल्लभाचार्याः कथयन्ति वेदाः श्रीकृष्णवाक्यानि ब्रह्मसूत्राणि चैव हि समाधिभाषा व्यासस्य प्रमाणं तच्चतुष्टयम्। तद्वदत्रापि दार्शनिकपरम्परायाम् अद्वैतवादे आचार्यचरणैः श्रीमच्छङ्कराचार्यैः बहवः ग्रन्थाः विरचिताः। तत्र केचन ग्रन्थाः सन्ति भाष्यग्रन्थाः, केचन ग्रन्थाः सन्ति स्तोत्रग्रन्थाः, तद्वत् केचन ग्रन्थाः सन्ति प्रकरणग्रन्थाः। तत्र प्रकरणग्रन्थेषु एतस्य विवेकचूडामणिरितिग्रन्थस्य समावेशः भवति। एतस्मिन् ग्रन्थे अध्यास अपनयनम् अर्थात मिथ्याज्ञानस्य नाशः
यदस्माकम् एकं दायित्वं वर्तते, एकं कार्यं वर्तते। एतस्मिन् सन्दर्भे यत् प्रकरणं चलति तत्र भगवत्पादाः कथयन्ति तमोद्वाभ्यां रजः सत्त्वात् सत्त्वं शुद्धेन नश्यति तस्मात् सत्त्वमवष्टभ्य स्वाध्यासापनयं कुरु। तर्हि अत्र भगवत्पादाः कथयन्ति यत् मनुष्यस्य स्वभावः वर्तते यत् तस्मिन् क्रियाशीलता भविष्यति। एवं च यदा यदा क्रियाशीलता भवति तदा तदा कार्यान्ते पुनः श्रमः भवति, मनुष्यः क्लान्तः भवति, श्रान्तः भवति इति कृत्वा पुनः स्वपीति। किन्तु कर्मत्यागं कर्तुं न शक्यते। एवं च मनुष्येण तु कर्म कृत्वा एव जीविका प्राप्तव्या अस्ति, एवं च जीवनं यापनीयमस्ति। ईशोपनिषदि अपि वचनं वर्तते, श्रुतिप्रमाणमस्ति यत् कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं शमाः। कलियुगे मनुष्यस्य आयुः 100 वर्षात्मकं कल्पितमस्ति। तर्हि एतानि सर्वाण्यपि वर्षाणि अस्माभिः किमपि किमपि कर्म कृत्वा एव यापनीयानि सन्ति। किन्तु तल्लक्ष्यं नास्ति। लक्ष्यमस्ति अस्माकम् ईश्वरप्राप्तिः, लक्ष्यमस्ति अस्माकम् आत्मलाभः, लक्ष्यमस्ति अस्माकम् आत्मज्ञानं, लक्ष्यमस्ति अस्माकं कोऽहम् इत्यस्य उत्तरं, लक्ष्यमस्ति अस्माकं महापुरुषाणां संसर्गेण स्वस्वरूपानुसन्धानं। तर्हि अत्र भगवत्पादैः पुनः अनेन श्लोकेन यद् निर्णीतमस्ति, यत् कथितमस्ति साररूपेण, तदित्थमस्ति यत् भगवतः अनुग्रहः तदा नाम यदा कस्यचित् सद्गुरोः सम्प्राप्तिः। किमर्थं सद्गुरोः सम्प्राप्तिः? तर्हि आत्मबोधः अपि भवेत्, एवं च तत्त्वबोधः अपि भवेत् इति कृत्वा भगवत्पादानाम् एकः ग्रन्थः अस्ति आत्मबोधः, एकः ग्रन्थः अस्ति तत्त्वबोधः। प्रकरणेऽस्मिन् पुनः अस्माभिः तदपि ज्ञेयं। दक्षिणामूर्तिस्तोत्रे ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः इति भगवत्पादानाम् एकः शिष्यः सुरेश्वराचार्यः, यः स्वगुरुं स्मृत्वा कथयति ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने। एकः अस्ति ईश्वरः, एकः अस्ति गुरुः, एकः अस्ति आत्मा अर्थात् स्वयं। तर्हि गणनायां कदाचित् अस्माभिः विचार्यते यत् तिस्रः मूर्तयः सन्ति, किन्तु पुनः सुरेश्वराचार्यस्य इदं कथनमस्ति यद् मूर्तिभेदविभागिने अत्र मूर्तिभेदः नास्ति, एकः एव अस्ति। व्योमवद्व्याप्तदेहाय अत्र ईश्वरो गुरुरात्मेति इत्यत्र प्रथमं पदं वर्तते विभोः, द्वितीयं पदमस्ति गुरोः, तृतीयं पदमस्ति स्वस्य नाम आत्मतत्त्वस्य स्वस्य। तर्हि मध्ये गुरुपदं स्थापितं किमर्थम्? एतस्मिन् भागे यद् आत्मपदम् अस्ति यः जीवात्मा अस्ति, एतस्मिन् भागे यः परमात्मा अस्ति, तयोः द्वयोः मेलनं कारयति कश्चित् गुरुः। नान्यथा परिचयः न भवति, जीवात्मपरमात्मनोः सङ्गमः न भवति। तर्हि अयं सङ्गमः कदा भवति? सद्गुरोः कृपाप्रसादेन। किन्तु सद्गुरोः कृपाप्रसादेन भवति, किन्तु तदर्थमपि
सत्वगुणस्य आवश्यकता भवति। शिष्यः यदा सात्विकतां प्राप्नोति पश्चात् बहु सरलतया गुरुः तं प्रेरयति, तं बोधयति। तर्हि अत्रापि ईश्वरप्राप्तिः, गुरुप्राप्तिः, ध्येयप्राप्तिः एतत् सर्वम् एतासां प्राप्तीनां विषये यदि अस्माभिः विचार्यते चेत् तदर्थं वेदेषु उपासनामार्गेण यद्यदुक्तमस्ति तत्तत् सर्वमत्र भक्तिमार्गेण पुराणेषु उपपुराणेषु अस्माकं धर्मग्रन्थेषु धर्मशास्त्रेषु च प्रोक्तं वर्तते। तदर्थम् एकः भक्तियोगः आवश्यकः। अतः अद्य अस्माभिः उच्यते यदि अवसरः मिलति चेत् नारदभक्तिसूत्रस्य एकं पारायणं कर्तव्यम्। अथातो भक्तिं व्याख्यास्यामः इति नारदभक्तिसूत्रस्य प्रथमं सूत्रमस्ति। तत्र देवर्षि नारदः भक्तितत्त्वेन किं किं निरूपयति। का भक्तिः, भक्तेः का व्याख्या, भक्तेः किं स्वरूपं, भक्तेः कानि उदाहरणानि, भक्त्याः का आवश्यकता, भक्तिः कतिविधा, एतत् सर्वं तत्र भवता देवर्षि नारदेन केवलं 84 सूत्रेषु यद् निरूपितं वर्तते तदेकवारं पठ्यम् अस्ति। पठ्यमस्ति नाम पठितुं योग्यं पठ्यं। ग्रन्थः पठ्यः अस्ति, सूत्रं पठ्यम् अस्ति, काव्यं पठ्यम् अस्ति। सा परमप्रेमरूपा अमृतस्वरूपा च। तर्हि नारदः भक्त्याचार्यः अस्ति। एवं च येन यस्मिन् विषये आचार्यकक्षा उत्तीर्णा वर्तते सः तस्मिन् विषये किमपि कथयति, निगदति चेत् तस्य तात्पर्यं भवति यद् एतस्मिन् विषये एतस्य नैपुण्यमस्ति इति कृत्वा वदति, अतः अस्माभिः श्रोतव्यम्। तर्हि देवर्षि नारदस्य नैपुण्यमस्ति भक्तिमार्गे, अतः सः भक्तिविषये वदति चेत् अस्माभिः श्रोतव्यं भवति। कर्मविषये देवर्षि नारदः किं कथयति इति यदि अस्माभिः श्रोतव्यमस्ति चेत् नारदस्मृतिः इति ग्रन्थः अस्ति। एवं च ज्ञानविषये देवर्षि नारदः किं कथयति इति यदि अस्माभिः पठ्यं वर्तते, श्रोतव्यमस्ति, ज्ञेयमस्ति चेत् नारदपञ्चरात्रम्। एवं प्रकारेण ज्ञानमार्गेऽपि देवर्षि नारदस्य प्रवृत्तिः, कर्ममार्गेऽपि देवर्षि नारदस्य प्रवृत्तिः, मार्गदर्शनं, निष्ठा, एवं च भक्तिमार्गेऽपि तस्य नैपुण्यं प्रावीण्यं च वर्तते इति कृत्वा अस्माभिः सः आचार्यः आश्रयणीयः, स्वीकर्तव्यः, ज्ञेयः। तर्हि भक्त्याः परिणामेन, भक्त्याः स्वरूपं ज्ञात्वा निष्कामभावेन समर्पणभावनया प्रीतिपूर्वकं निष्ठया यत्किमपि करणीयमस्ति तद् यदि वयं निष्ठया कुर्मः, प्रामाणिकतया कुर्मः चेत् शनैः शनैः तमोगुणस्य नाशः, रजोगुणः शैथिल्यतां प्राप्नोति, एवं च सत्त्वगुणस्य उदयः भवति। किन्तु तदर्थमपि प्रोक्तं वर्तते आचार्यैः अहन्तायाः त्यागः, ममतायाः त्यागः, अहङ्कारस्य नाशः, एवं च इच्छाराहित्यं जीवनं यदा भवति तदानीं वासनानां क्षयः, न केवलं वासनानां क्षयः इत्यस्मिन् विषये विचारः कर्तव्यः, अपि तु नूतनानां वासनानाम् आविर्भावः न भवेत्, उदयः न भवेत्। पुरातन इच्छानां अस्तः भवेत्, तत्तु अस्माभिः ज्ञेयं, किन्तु नूतनानाम् इच्छानाम् उदयः न भवेत्
तदपि अस्माभिः द्रष्टव्यं वर्तते इति कृत्वा तादृशी स्थितिः यदा आगच्छति तस्मिन् समये सात्विकतायाः उदयः भवति। पश्चात् अस्माभिः विचारणीयं भवति यत् इदानीं शब्देन अस्माभिः किं ज्ञेयं, तत्र केषां स्वभाव समावेशः भवति। तर्हि अत्र इदानीं सत्त्वशब्दः अस्माभिः ज्ञेयः वर्तते। कारणं भगवत्पादे उक्तं यत् सत्त्वस्याश्रयेण त्वया स्वाध्यासापनयं कुरु इति उक्तं वर्तते। तस्मात् सत्त्वमवष्टभ्य, तर्हि आदौ तु तमोगुणस्य नाशः, रजोगुणस्य शैथिल्यं नाशः वा, किन्तु इदानीम् अस्माभिः ज्ञेयं वर्तते यत् तस्मात् सत्त्वमवष्टभ्य। भगवत्पादे उक्तं तथापि त्वया एकवारं सत्त्वगुणस्य आश्रयस्तु कर्तव्यः भविष्यति। तेन सत्त्वाश्रयेण किं भविष्यति? तर्हि तेन सत्त्वाश्रयेण भविष्यति स्वाध्यास अपनयम्, अर्थात् मिथ्याज्ञानस्य नाशः, भ्रमात् निवृत्तिः, भ्रमनिवारणम्, एतत् सर्वं भविष्यति। अतः अस्माभिः इदं बहु सावधानेन ज्ञेयं वर्तते यद् अयं सत्त्वगुणः यदा वृद्धिं गच्छति पश्चात् का स्थितिः, का अवस्था, किं कार्यं, किं दायित्वं, तर्हि यथा यथा सत्त्वगुणस्य अभिवृद्धिर्भवति तथा तथा अस्माकं निष्ठा प्रभौ स्थिरा भवति। अस्माकम् आश्रयः एकः विभुः एव अस्ति इति दृढा भावना भवति। ईश्वरस्य या सत्ता वर्तते, ईश्वरस्य यद् कार्यमस्ति, कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः अस्ति इति भावना शनैः शनैः दृढा भवति यदा मनुष्यः सत्त्वगुणे भवति। तर्हि अनेन सत्त्वगुणेन अस्माभिः सः लाभः स्वीकर्तव्यः भवति। अथवा कदाचित् पूर्णरूपेण सत्त्वगुणस्य परिचयः नास्ति, यदि अस्माकं जीवने, अस्माकं व्यवहारे, अस्माकं विचारे, तर्हि किं? तर्हि ईश्वरे दृढा भक्तिः अस्ति, विभौ मम पूर्णनिष्ठा अस्ति, ईश्वरस्य सत्ताम् अहं स्वीकरोमि, यत्किमपि भवति तद् भगवदिच्छया भगवत्कृपया भवति इति भावः समुदेति। यदि एतेषां सर्वेषामपि प्रश्नानाम् उत्तररूपेण आम् सत्यम् एवं प्रकारेण यदि उत्तराणि आगच्छन्ति चेत् एतस्य एकस्य तात्पर्यं भवति सत्त्वगुणस्य बाहुल्यं, माहात्म्यं अस्माभिः स्वीक्रियते, एवं च अयमेव सत्त्वगुणः अस्ति इति वक्तुं शक्यते। तर्हि शनैः शनैः यथा अस्माभिः श्रीमद्भागवत महापुराणस्य आश्रयः क्रियते चेत् प्रथमस्कन्धात्, न केवलं प्रथमस्कन्धात् अपि तु माहात्म्यात् भागवतान्तं यावत् यानि यानि तत्र पात्राणि सन्ति तेषां सर्वेषामपि पात्राणाम् एका एव निष्ठा वर्तते। ते सर्वेपि कालक्रमेण ईश्वरस्य सत्तां स्वीकुर्वन्ति। यथा माहात्म्ये गोकर्णः अस्ति, भगवदिच्छां स्वीकरोति। स्वयं देवर्षि नारदः अपि सनत्कुमाराणां संसर्गेण भक्त्याः दुःखं वारयितुं, दुःखात् निवृत्तां कर्तुं श्रीमद्भागवत महापुराणस्य आश्रये स्थित्वा तत्करोति, ज्ञानवैराग्ययोः दुःखं वारयति। प्रथमस्कन्धे पुनः उत्तरा अपि भगवच्छरणं प्राप्नोति, एवं च कथयति पाहि पाहि महायोगी देवदेव जगत्पते, नान्यं त्वद्भयं पश्ये यत्र मृत्युः परस्परम्। तद्वत् माता कुन्ती अपि कथयति यद् विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यस्याद पुनर्भवदर्शनं। नमः पंकजनाभाय, नमः पंकजमालिने, नमः पंकजनेत्राय, नमस्ते पंकजांग्रये।
इति स्तुत्या कुन्ती अपि स्वीकरोति ईश्वरस्य सत्ता अस्ति तस्य इच्छया भवति किन्तु अहम् इच्छामि मम जीवने दुःखानि भवन्तु येन भगवत् स्मरणं भवेत्। किमर्थम् एतानि उदाहरणानि इदानीम् अस्माभिः स्मर्यन्ते? कारणम् एकमेव वर्तते, तत्र तत्र तासु तासु अवस्थासु तेषु तेषु पात्रेषु तस्मिन् तस्मिन् समये सत्वगुणस्य आविर्भावः सञ्जातः इति कृत्वा तैः भक्तैः भगवान् स्मृतः। भगवत् स्मरणं येन भवति सः सत्वगुणः। कथनस्य इदं तात्पर्यं, यथा पितामहः भीष्मः अपि बाणशय्यायां सुप्त्वा गमनावसरे भगवन्तं स्मरति एवं च प्रार्थयति, सदेव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोल्लसन् मुखाम्बुजोध्यानपथश्चतुर्भुजः। पितामहेनापि अन्तिमकाले भगवान् स्मृतः। एवं च भगवद्गीतायां गतदिनेव अस्माभिः उक्तं यत् मनुष्यः यदा शरीरं त्यजति तस्मिन् समये यदि सः सत्वगुणे भवति चेद उत्तमं दिव्यं भव्यं च लोकं प्राप्नोति, भगवद्धाम प्राप्नोति। यदा सत्वे प्रवृद्धेतु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते इति भगवद्गीतायाः वचनमस्ति। भगवान् कथयति 14 अध्याये। द्वितीय स्कंदे पुनः राजा परीक्षित पूर्णरूपेण भगवदाश्रयं कृत्वा गुरोः सान्निध्यं स्वीकृत्य गंगातटे श्री सुखदेव मुनिं श्रोतुम् उपविशति। सत्वगुणस्य आविर्भावः सञ्जातः। एतानि उदाहरणानि कानि सन्ति? अत्र भगवत्पादैः यदुक्तं तस्मात् सत्वमवष्टभ्य, आचार्यचरणाः श्रीमत् शङ्कराचार्याः तस्मात् सत्वमवष्टभ्य इति पदेन यत् कथयन्ति तस्य उदाहरणानि श्रीमद्भागवत महापुराणे तृतीय स्कंदे पुनः विदुरः मैत्रेय मुनिम् उद्धवं च संप्राप्य भगवदाश्रितः भवति। चतुर्थ स्कंदे ध्रुवेणापि तथैव तपश्चर्यां कृत्वा भगवदाश्रयः कृतः। एवं च सात्विकता संप्राप्ता। पंचम स्कंदे तथैव जडभरतोऽप्यस्ति, प्रियव्रतः अस्ति, ऋषभदेवः अपि तथैव उपदिशति। एवं च सत्वगुणे ते तिष्ठन्ति भवन्ति। षष्ठे स्कंदे पुनः अजामिलः नारायण इति शब्देनैव केवलं भगवदाश्रयं कृत्वा भगवतः नामस्मरणं कृत्वा अन्ते मतिः सा गति इति न्यायेन भगवता तत्कृतं। तर्हि एवं प्रकारेण अत्र भगवत्पादाः यथा यथा तस्मात् सत्वमवष्टभ्य इति शब्देन यत् कथयन्ति, सप्तमस्कन्धे पुनः भवतु विरोधरूपेणापि, किन्तु हिरण्यकशिपुः भगवन्तं स्मरति किन्तु तत्र विरोधभक्तिः अस्ति। किन्तु अस्माभिस्तु स्मरणं कर्तव्यं भवति प्रह्लादस्य, किन्तु प्रह्लादस्य पिता अस्ति इति कृत्वा आदौ अस्माभिः पिता स्मर्यते, पश्चात् पुत्रस्य स्मरणं स्वतः एव भवति, स्वतः एव जायते। अतः प्रह्लादः अपि स्मरणभक्त्या सात्विकतां सम्पाद्य भगवन्तं स्मरति, अर्थात् सत्वगुणे स्थितः। अष्टमस्कन्धे पुनः राजा बलिः वामनं प्राप्नोति, भगवन्तं प्राप्नोति। यज्ञेन सात्विकता सम्प्राप्ता, कारणं तत्र यज्ञकार्यं वर्तते, अतः यज्ञकर्मणा सः बलिः सात्विकतां प्राप्नोति। नवमस्कन्धे पुनः अम्बरीषः अस्ति, सः तथैव वर्तते, सात्विकतां सम्प्राप्नोति। दशमस्कन्धे गोप्यः सन्ति, एवं च तत्रापि विविधानि उदाहरणानि सन्ति। एकादशस्कन्धे पुनः नवयोगीश्वराः सन्ति, दत्तात्रेयस्य 24 गुरवः सन्ति। कथनस्य तात्पर्यम् एतेषु सर्वेषु उदाहरणेषु यदि अस्माभिः किमपि ज्ञेयमस्ति तद् ज्ञेयं तत्त्वं वर्तते, सात्विकता सम्पादनं यदा भवति तदा भगवन्निष्ठा भवति। एतैः सर्वैः यथा कथमपि भगवतः कृपा प्रसादेनैव या सात्विकता सम्पादिता सम्प्राप्ता, पश्चात् तेन कारणेन किं जातं? तेन कारणेन
भगवती निष्ठा जाता, सात्विकतायाः अभिवृद्धि संप्राप्ता, तेन भगवती निष्ठा जाता, ईश्वरस्य सत्ता स्वीकृता, एवं च कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः अस्ति इति बहु सद्भावपूर्वकम् एतैः सर्वैः ज्ञापितं। तदर्थम् अस्माभिः शास्त्राणि स्वीकर्तव्यानि भवन्ति। कारणं शास्त्रेषु ईश्वरसत्तायाः स्वीकृतिः वर्तते। ईश्वरः अस्ति। यदा दुःखानि आगच्छन्ति, भूकम्पः भवति, आधिदैविकं दुःखम् आगच्छति, तदानीं कदाचित् अस्माभिः स्मर्यते यद् इदानीं यत्किमपि करिष्यति भगवान् करिष्यति। किन्तु सहजावस्थायां यदा वयं भवामः तदानीम् अस्माभिः ईश्वरस्य सत्ता न स्वीक्रियते वा सत्तायाः स्मरणं न भवति, यद् ईश्वरेच्छया एतद् भवति इति। अत्र अहम् अनेन व्याजेन तत् प्रतिपादयितुं निरूपयितुम् इच्छामि यत् तस्मात् सत्त्वमवष्टभ्य इति शब्देन अस्माभिः किं ग्राह्यं, किं स्वीकर्तव्यं। तर्हि अत्र उक्तं यदा यदा मनुष्यः सात्विकवासनासम्पन्नः भवति तदा तदा विभौ तस्य निष्ठा वर्तते, प्रभौ तस्य विश्वासः अस्ति, समर्पणं वर्तते, तद् व्यक्तं भवति। सात्विकतायाः तत् प्रमाणं वर्तते, सात्विकतायाः तत् चिह्नमस्ति। तर्हि अत्रापि अस्माभिः इदं ज्ञेयं वर्तते। भगवद्गीतायां यथा अर्जुनः कथयति, शिष्यस्तेऽहं साधिमां त्वां प्रपन्नम्। अर्जुनेपि यदा विषादः स्थितः आसीत्, भगवता विषादनिवृत्तिः कृता, तस्मिन् समये अर्जुनः अपि आदौ प्रपन्नतां प्राप्नोति, शरणागतिं प्राप्नोति। तर्हि शरणागतिः अपि सात्विकतायाः एकं चिह्नं वर्तते। एवमेव शरणागतिः नागच्छति जीवने। तर्हि अत्रापि इदं प्रोक्तं वर्तते यदि यत् समर्पणमस्ति, प्रपन्नता अस्ति, निष्ठा अस्ति, तया निष्ठया, तेन समर्पणेन, तया प्रपन्नतया किं किं भविष्यति। तर्हि अत्र उक्तं वर्तते यत् शनैः शनैः अस्माकं सर्वाः अपि अपेक्षाः शान्ताः भविष्यन्ति। पश्चात् मनुष्ये अधिकाः मनोरथाः न भविष्यन्ति। यथा यथा मनुष्यः सत्वगुणे अधिकं तिष्ठति, भगवदिच्छां भगवत्सत्तां च पूर्णरूपेण स्वीकरोति मनुष्यः, पश्चात् तस्य हृदि बहवः मनोरथाः न भवन्ति। नान्यथा शास्त्रेषु उक्तं वर्तते मनोरथानां न समाप्तिरस्ति। इच्छानां पूर्तिः, इच्छानां समाप्तिः कदापि न भवति। किन्तु कदा भवति? अवसरः एकः प्रदत्तः। यदि त्वं सत्वगुणे भविष्यसि चेद् अपेक्षाः शान्ताः भविष्यन्ति। यथा यथा अपेक्षाः शान्ताः भवन्ति, विक्षेपाः न्यूनाः भवन्ति, अंतःकरणं शुद्धं भवति, सात्विकवासना अपि तेन कारणेन पूर्णतां गमिष्यति। प्रारंभदशायां सात्विकवासनायां शिवसंकल्पानां समुत्पत्तिर्भविष्यति, किन्तु यथा यथा सा स्थितिः चिरंतना भविष्यति तथा तथा सात्विकवासनायाः अपि ह्रासः भविष्यति, ताः इच्छाः अपि पूर्णाः भविष्यन्ति। एवं च सत्त्वातीता अवस्था आगच्छति। ईश्वरस्य अवस्था वर्तते गुणातीता अवस्था, किन्तु अस्माकम् अवस्था वर्तते सात्विकातीता अवस्था। सा अवस्था अस्माभिः प्राप्तव्या वर्तते। पुनरेकवारमहं भगवद्गीतां स्मरामि। 14. भगवद्गीतायां मानापमानयोस्तुल्यस्तुल्यमित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते वा मानापमानयोस्तुल्यमित्रारिपक्षयोः। तर्हि अयं भगवान् कीदृशः? तर्हि तत्र उक्तं गुणातीतः स उच्यते। अत्र च अस्माकम् अवस्था का वर्तते वा का अस्माकम् अवस्था, का अवस्था अस्माभिः ग्राह्या स्वीकर्तव्या? तर्हि सात्विकातीता अवस्था स्वीकर्तव्या। अत्र नूतनः एकः शब्दः अस्माभिः ज्ञेयः, सात्विकातीता स्थितिः, अर्थात् सत्वगुणात् अपि उपरि अस्माभिः स्थातव्यं, यत्र सात्विकमनोरथाः अपि न सन्ति। एवं प्रकारेण यदा स्थितिः आगच्छति तस्मिन् समये आत्मसाक्षात्कारस्य एका भूमिका
स्पष्टा भवति। अनया भूमिकया तस्मात् सत्वम् अवष्टभ्य, अर्थात अनया भूमिकया स्वाध्यासापनयं कुरु। एतद् यद् ध्रुववाक्यमस्ति तद् ध्रुववाक्यं स्पष्टं भवति। अतः भगवत्पादैः श्रीमच्छङ्कराचार्यैः उक्तं यत् प्रयत्नः यदि कर्तव्यः अस्ति चेत् सर्वप्रथमः अस्माकं प्रयासः तादृशः भवतु यत्र सत्वगुणस्य अभिवृद्धिर्भवति। येन सत्वगुणस्य अभिवृद्धिर्भवेत् आदौ तत् अस्माभिः चेतव्यं, तस्य चयनम् अस्माभिः कर्तव्यम्। अस्माकं पुरस्तात् बहवः विषयाः सन्ति, किन्तु तेषु विषयेषु के विषयाः अस्माभिः चेतव्याः, तर्हि आदौ निर्णयः कर्तव्यः। एतेषु सर्वेषु विषयेषु तादृशः कः विषयः वर्तते यस्याश्रयेण मम सात्विकतायाम् अभिवृद्धिर्भविष्यति, तादृशः कः विषयः, सः विषयः स्वीकर्तव्यः। विषयाः बहवः सन्ति। ध्यायतो विषयान् पुंसः, बहूनां विषयाणां चिन्तनं भवति, किन्तु तेषु सर्वेषु विषयेषु कः विषयः अस्माभिः स्वीकर्तव्यः, तर्हि यस्मात् विषयात् सत्वलाभः भवति सः विषयः अस्माभिः स्वीकर्तव्यः। यथा विश्वविद्यालये अध्येतुं छात्राः आगच्छन्ति तर्हि तस्मिन् समये तस्य पुरस्तात् बहवः विषयाः भवन्ति। मया किं स्वीकर्तव्यं, साहित्यं, व्याकरणं, दर्शनं, ज्योतिषं, योगः, एवं प्रकारेण पुराणेतिहासः, वेदः, बहवः विषयाः सन्ति। कः विषयः मया स्वीकर्तव्यः, तर्हि आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः। यदि मनुष्यस्य अन्तिमं परमं चरमं लक्ष्यं भगवत्स्मरणमेवास्ति तर्हि येन विषयेण भगवत्स्मरणं भवति सः विषयः अस्माभिः स्वीकर्तव्यः भवति इति निर्णयः आदौ भवति चेत् सात्विकतायां केन प्रकारेण वृद्धिर्भवति तद्वयमपि ज्ञातुं न प्रभवामः। तेन प्रकारेण सत्वलाभः भवति। तर्हि अत्र भगवत्पादैः उक्तं तस्मात् सत्वमवष्टभ्य, सत्वगुणलाभेन स्वाध्यासापनयं कुरु, अर्थात मिथ्याज्ञानस्य निवारणं कुरु। मिथ्याज्ञानात् निवृत्तिः तेन भविष्यति। तर्हि अयमपि एकः उपायः दर्शितः, किन्तु क्रमेण भवति। मनुष्यरूपेण यदा अस्माभिः भूतले आगमनं क्रियते वा अस्माकम् आगमनं भवति, वयम् आगच्छामः चेत् त्रिभिः गुणैः इदं शरीरं निर्मितमस्ति इति कृत्वा त्रयाणामपि गुणानाम् अत्र बाहुल्यं भविष्यति। किन्तु शनैः शनैरुपरमेत्, शनैः शनैः क्रमेण अस्माभिः आदौ तमोगुणात् निवृत्तिः, ततः रजोगुणात् निवृत्तिः, ततः सात्विकगुणे अधिककालं यावत् स्थितिः, पश्चात् शनैः शनैः सत्वगुणात् अपि निवृत्तिः इति सोपानानि दर्शितानि सन्ति। एतैः सोपानैः अस्माभिः स्वाध्यासापनयं कुरु। पुनः भगवत्पादानाम् आदेशः वर्तते यत् कुरु, त्वं कुरु। एतस्य एकः अर्थः भवति अहं कृतवान् त्वं कुरु। मम अज्ञाननिवारणं जातम्, इदानीं तवापि अज्ञाननिवारणं भवतु, अतः तदर्थम् आयासं कुरु, प्रयत्नं कुरु, प्रयासं कुरु। प्रयत्नेन प्रयासेन तु भवति। प्रयत्नेन धीराः समुद्रं तरन्ति, प्रयत्नेन वीरा गिरिं लङ्घयन्ति, प्रयत्नेन विज्ञाः वियत्युत्पतन्ति, प्रयत्नो विधेयः प्रयत्नो विधेयः। प्रयत्नः अस्माभिः कर्तव्यः भवति। उपायाः सन्ति, समस्याः सन्ति, समाधानमस्ति। तथापि न, ध्यानेन शृण्वन्तु, समस्या अस्ति, समाधानानि सन्ति।
यदि एका समस्या वर्तते चेत् बहूनि समाधानानि सन्ति। बह्व्यः समस्याः सन्ति चेत् एकं समाधानमस्ति इति न, बह्व्यः समस्याः सन्ति चेत् बहूनि समाधानानि सन्ति इत्यपि न, अपि तु एका समस्या अस्ति चेदपि बहूनि समाधानानि सन्ति। यथा केवलं ज्ञानाय उदाहरणाय कथयामि। एका समस्या अस्ति। का समस्या अस्ति? इदानीम् अत्र यः विषयः चलति तर्हि समस्या का? यद् प्रकरणं चलति तेन प्रकरणाधारेण यदि अस्माभिः अत्र प्रष्टव्यं भवति, यदि भवन्तः सावधानेन शृण्वन्ति चेत् किं कथयिष्यन्ति, अत्र का समस्या वर्तते एतस्मिन् प्रकरणे? तर्हि एतस्मिन् प्रकरणे ध्रुववाक्यं यदस्ति, अन्तिमचरणं यदस्ति, सा समस्या वर्तते। अर्थात् मिथ्याज्ञानं, भ्रमः, भ्रान्तिः इति एका समस्या। तर्हि समस्या एका अस्ति, किन्तु समाधानं अन्येषु त्रिषु चरणेषु वर्तते। अतः एतद् अस्माभिः अवगन्तव्यं, श्रोतव्यं, मन्तव्यं, निदिध्यासितव्यं च। आत्मावारे द्रष्टव्यः, श्रोतव्यो, मन्तव्यो, निदिध्यासितव्यः। तद्वदत्र उक्तं। समस्या एका, भ्रमनिवारणं, भ्रान्तिनिवारणम्, अज्ञाननिवारणं, मोहनाशः। किन्तु तदर्थम् उपायाः। तर्हि आदौ तमोगुणस्य त्यागः, रजोगुणात् निवृत्तिः, सत्त्वगुणे स्थितिः, सत्त्वगुणात् निवृत्तिः, आत्मनिष्ठा, स्वस्मिन् स्थितिः, मनोनाशः। एवं प्रकारेण समस्या एका, किन्तु बहूनि समाधानानि। तद्वद् यदि आत्मलाभः प्राप्तव्यः अस्ति, आत्मकल्याणं प्राप्तव्यमस्ति, तर्हि केन आत्मकल्याणम् इति एकः प्रश्नः, एका समस्या। आत्मकल्याणं केन? तर्हि शास्त्रेषु उक्तं बहवः यज्ञाः सन्ति। यज्ञः इति एकं समाधानं, किन्तु यज्ञेषु अपि बहवः यज्ञाः, द्रव्ययज्ञास्, तपोयज्ञाः, योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। एवं प्रकारेण तपः, दानं, धर्मः, सेवा, तितिक्षा, बहूनि समाधानानि सन्ति। तर्हि एतेषु समाधानेषु किमपि एकं समाधानम् अस्माभिः स्वीकर्तव्यं। तस्मात् सत्त्वम् अवष्टभ्य स्वाध्यासापनयं कुरु। अस्तु, कालः सञ्जातः। द्वाभ्यां श्लोकाभ्याम् अत्रैव एतत् सत्रं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद्, धर्मस्य पराभवः, प्राणिनां चैव सद्भावः, भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।